अरुणा करुणातरङ्गिताक्षी धृतपाशाङ्कुश पुष्पबाण चापादिभिरा ग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभचतुर्बाहुसमन्विता मुद्यत रागस्वरूपपाषाढ्य क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेष् कोदण्ड पञ्च तन्मात्रसायका निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नागसौगन्धिकरसत्र का च कुरुविन्दमणिश्रेणीकनकोटीरमण्डिता अष्टमीचन्द्रविभ्राज दलिकस्थलशोभिता मुखचन्द्रकळङ्काभमृगनाभिविशेषका वदन स्मर माङ्गल्य गृहतोरणचिल्लिका वक्त्रलक्ष्मीपरीवाह चलन्मीनाभोचना नवचम्पकपुष्पाभनासा दण्डविराजिता ताराकान्ति तिरस्कारिनासा भरणभासुरा कदम्बमञ्जरी क्लुप्तकर्णपूरमनोहरा ताटङ्कयुगलीभूततपनोडुपमण्डला पद्मरागसिराजस्य परिभावि कपोलभूः नवविद्रुमबिम्बश्री न्यक्कारिरदनच्छदा शुद्धविद्याङ्कुराकार द्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीटिकामोदसमाकर्षि दिगन्तरा निजसल्लापमाधुर्य विनिर्भर्त्सित कच्छपि मन्दस्मितप्रभापूरमज्जत् कामेश मानसा अनाकलितसादृश्य चिबुक श्री विराजिता कामेश बद्ध माङ्गल्यसूत्रशोभितकन्धरा कनकाङ्गदकेयूर कमनीय भुजान्विता रत्नग्रैवेय चिन्ता मुक्ता फलान्विता कामेश्वर प्रेम रत्नमणिप्रतिपणस्तनी नाभ्यालवाल रोमाणि लता फलकुच त्वयि लक्ष्य रोम लता धारदासमुन्नेय मध्यमा स्तनभारदलन् मध्य पट्टबन्धवळि

न कदीधिति सञ्चन्न सरोरुह तमोगुणा पदद्वयप्रभाजारपराकृतसरोरुहा सिञ्जा न मणि मञ्जीरमण्डितश्रीपदाम्बुजा मराळी मन्दगमना महालावण्यसेव सर्वा ऋणान्नवद्याङ्गी सर्वा भरणभूषिता शिवकामेश्वरां कस्था शिवा स्वाधीनवल्लभा सुमेरुशृङ्गमध्यस्था श्रीमन्नगर नायिका चिन्तामणि गृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माटवीसंस्था कदम्बवनवासिनी सुधासागर मध्यस्था कामाक्षी कामदायिनी देवर्षिगण संघाता स्तूयमानात्मवैभवा भण्टासुरवधोद्युक्त शक्तिसेना समन्विता ी समारूढ सिन्धुरव्रज सेविता अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरवृता चक्रराजरधारूढ सर्वायुधपरिष्कृता ज्ञेय चक्ररधारूढ मन्त्रिणी परिसेविता किरिचक्ररधारूढदण्डनाद पुरस्कृता ज्वालामालिनि काक्षिप्त वह्नि प्रागारमध्यगा भण्ड सैन्यवधोद्युक्त शक्तिविक्रम हर्षिता नित्या पराक्रमाटोपनिरीक्षण समुत्सुका भण्डपुत्र वधोद्युक्त बाला विक्रमनन्दिता मन्त्रिण्यं वा विरचित विषङ्गवधतोषिता विशुक्रप्राणहरणी महागणेश निर्भिन्न विघ्नयन्त्र प्रहर्षिता भण्डासुरेन्द्र निर्मुक्त शस्त्र प्रत्यस्त्रवर्षिणी कराङ्गुलि नखोत्पन्न नारायण दशाकृतिः महापाशुपतास्त्राग्निर्दग्धासुरसैनिका कामेश्वरास्त्र निर्दग्ध सभण्डासुरशून्यका ब्रह्मोपेन्द्र महेन्द्रादिदेव संस्कृत वैभव हर नेत्राग्निसन्दग्धकामसञ्जीवनौषधिः श्रीमद्वाग्भवकूटैकस्वरूपमुखपङ्कजा कण्ठाधः कटिपर्यन्तमध्यकूटस्वरूपिणी शक्तिकूटैकतापन्नकट्यधोभागधारिणी का मूलमन्त्रात्मिका मूलकूटत्रय कलेभरा कुलामृतैकरसिका कुलसंकेतपालिनी कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी अकुला समयान्तस्था समयाचार तत्परा मूलाधारैकनिलया ब्रह्मग्रन्थिविभेदिनी मणिपुरान्तरुदिता विष्णुग्रन्थिविभेदिनी आज्ञाचक्रान्तराळस्था रुद्रग्रन्थिविभेदिनी सहस्राराम्बुजारूढा सुधासाराभिवर्षिणि टिल्लता समरुचिषट्चक्रोपरि संस्थिता महाशक्तिकुण्डलिनी बिसतन्तुतनीयसी भवानी भावनागम्या भवारण्यकुटारिका भद्रप्रिया भद्रमूर्तिर्भक्तसौभाग्यदायिनी भक्तिप्रिया भक्तिगम्या भक्तिभस्या भयापहा शाम्भवी चारदाराध्या सर्वाणि सर्वदायिनी शाङ्करी श्रीकरी साध्वी शरच्चन्द्रनिभानना शातोदरी शान्तिमती निराधारा निरञ्जना निर्लेपा निर्मला नित्या निराकारा निराकुला निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया नित्यशुद्धा नित्यबुद्धा निरवद्या निरन्तरा निष्कारणा निष्कळङ्कार निरुपाधिरा निरागारागमदनी निर्मदा मदनासिनी निश्चिन्ता निरहङ्कारा निर्मोहामोहनासिनी निर्म मामता हन्त्री निष्पापापनासिनी निष्क्रोधा क्रोधशमनि निर्लोभालोभनासिनी निःसंशया संशयग्निर्भवा भवनासिनी निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी निर्नाशा मृत्युमधनी निष्क्रिया निष्परिग्रहा निस्तुला निरचिकुरा निरपाया निरत्यया दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा दुष्ट दूरा दुराचार सर्वज्ञा करुणा सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मनी माहेश्वरी महादेवी महालक्ष्मी मृडप्रिया महारूपा महापूज्या महापातकनासिनी महामाया महासत्त्वा महाशक्तिर्महारतिः महाभोग महेश्वर्य महावीर्य महाबल महाबुद्धिर्महासिद्धिर्महायोगीश्वरेश्वरी महातन्त्र महामन्त्र महायन्त्र महासना महायागक्रमाराध्या महाभैरव महेश्वर महाकल्प महाताण्डव साक्षिणी महाकामेश महिषी महात्रिपुरसुन्दरी चतुष्षष्ट्युपचाराढ्या चतुष्षष्टि कलामयी महाचतुष्षष्टिकोटियोगिनी गणसेविता मनुविद्या चन्द्रविद्या चन्द्रमण्डलमध्यगा चारुरूपा चारुहासा चारु चन्द्रकलाधरा चारु चारु चरा चर जगन्नाथ पार्वती पद्मनयना पद्मरागसमप्रभा पञ्चप्रेतासनासीना पञ्च ब्रह्मस्वरूपिणि चिन्मयी परमानन्दा विज्ञानघनरूपिणि ध्यानध्यातृध्येयरूपा धर्मा धर्म विवर्जिता विश्वरूपा जागरिणि स्वपन्तितैजसात्मिका सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी संहारिणी रुद्ररूपा तिरोधानकरीश्वरी सदा शिवानुग्रहदा पञ्चकृत्यपरायणा भानुमण्डलमध्यस्था भैरवी भगमालिनी। पद्मासना भगवती पद्मनाभसहोदरी उन्मेषनिमिषोत्पन्न निमिषोत्पन्न विपन्नभुवनावः सहस्र शीर्षवदना सहस्राक्षि आ ब्रह्म कीटजननी वर्णाश्रम विधायिनी निजाज्ञा पुण्या पुण्यफलप्रदा श्रुतिसीमन्त कृतपादाब्जधूलिका सकलागम सन्दोह पूर्णा भोगिनी भुवनेश्वरी अम्बिकानादिनिधना हरिब्रह्मेन्द्र नारायणी नादरूपा नाम विवर्जिता ह्रीङ्कारी ह्रीमति हृद्या हेयोपाधेयवर्जिता राजराजार्चिता रग्नी रम्या राजेव रोचना रञ्जनी रमणीरस्यात् किङ्किणी मेखला रमा रागेन्दुवदना रतिरूपा रतिप्रिया रक्षाकरी राक्षसघ्नी रामा रमणलम्पट काम्या कामकलारूपा कदम्ब कल्याणी जगति कन्दा करुणारससागरा कलावति कला लापा कान्ता कादम्बरी प्रिया वरदा वामनयन वारुणी मद विश्वाधिका वेद्या विधात्री वेद वेद्या विन्ध्याचलनिवासिनी विधात्रिवेद जननि विष्णुमायाविलासिनी क्षेत्रस्वरूपा क्षेत्रे सि क्षेत्रक्षेत्रज्ञपालिनी क्षयवृद्धि विनिर्मुक्ता क्षेत्रपाल समर्चिता विजया विमला वन्द्या वन्दारुजलवत्सला वाग्वादिनी वा मकेसि भक्तिमत्कल्पलतिका पशुपासविमोचनी संहृता शेषपाषण्डा सदाचारप्रवर्तिका पत्रयाग्निसन्तप्तसमाह्लादवचन्द्रिका तरुणी तापसाराध्या तनुमध्या तमोपहा चितिस्तत्पदलक्ष्यार्धा चिदेकरसरूपिणी स्वात्मानन्दलवीभूतब्रह्माद्यानन्दसन्ततिः परा प्रत्यक्षिति रूपा पश्यन्ती परदेवता मध्यमा वैखरी रूपा भक्तमानसहंसिका कामेश्वरप्राणनाडी कृतज्ञा कामपूजिता शृङ्गाररसम्पूर्णा जया जारन्धर स्थिता वोड्याणपीठनिलया बिन्दुमण्डलवासिनी रहो रहस्तर्पण साक्षि वर्जिता युक्ता परिपूरिता नित्यक्लिन्ना निरुपमा निर्वाणसुखदायिनी नित्या षोडशिकारूपा श्रीकण्ठार्धशरीरिणि नि। प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी मूलप्रकृतिरव्यक्ता व्यक्ता व्यक्तस्वरूपिणि व्यापिनी विविधाकार विद्या विद्यास्वरूपिणि महाकामेश नयन कुमुदाह्लादकौमुदी भक्तः तमोभेदभानु मद्भानुसन्ततिः शिव दूती शिवाराध्या शिवमूर्तिः शिवङ्करी शिवप्रिया शिवपरा शिष्ठेष्ठा शिष्ठपूजिता अप्रमेया स्वप्रकाशा मनोवाचा मगोचरा चिरिच्छक्तिश्चेतनारूपा जडशक्तिर्जडात्मिका गायत्री व्याहृतिः सन्ध्या द्विजबृन्दनिषेविता त्वमयी पञ्चकोशान्तरस्थिता निस्सी मम हिमानित्य यौवनामदशालिनी मदघूर्णित रक्ताक्षी मदपाटल गण्ड भूः चन्दन द्रव दिग्धाङ्गी चाम्पेय कुसुमप्रिया कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी कुलकुण्डालया कुमारगणना धाम्बा तुष्टि पुष्टिर्मतिर्धुतिः शान्तिस्वस्तिमती कान्तिर्नन्दिनी विघ्ननासिनी तेजोवति त्रिडयना लोलाक्षी कामरूपिणि मालिनी हंसिनी माता मलयाचलनिवासिनी सुमुखी नलिनी सुभ्रुशोभना सुरनायिका कालकण्ठी कान्तिमती वज्रेश्वरी वाम देवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी विशुद्धचक्रनिलया रक्तवर्णा त्रिलोचना खट्वाङ्गादिप्रहरणा वदनैकसमन्विता पायसान्न प्रिया त्वक्स्था पशु लोकभयङ्करी अमृतादिमहासक्तिसंवृताडाकिनीश्वरी अनाहताब्जनिलया भावदनद्वया दं श्रोज्जलाक्ष मालादिधरा रुधिर संस्थिता कालरात्र्यादिशक्त्यौघवृता स्निग्धौ दन प्रिया स्वरूपिणी वज्राधिकायुधोपेता डामर्यादिभिरावृता रक्तवर्णा मांसनिष्ठा सनिष्ठा सुखदा लाकिन्यम्बा स्वरूपिणी स्वाधिष्ठानाम्बु जगता चतुर्भक्त्र मनोहरा सूराद्यायुध सम्पन्ना पीतवर्णाति गर्विता वेदोदिष्ठा मधुप्रेता बन्दिन्यानि समन्विता दध्यन्नासक्तहृदया काकिनीरूपधारिणी मूलाधाराम्बुजारूढा पञ्च भक्त्रास्थि संस्थिता अङ्कुशादिप्रहरणा वरदादिनिषेविता मुद्गौदना सक्तचित्ता साकिन्यम्बा स्वरूपिणी आज्ञाचक्राब्जलिलया शुक्लवर्णा षडानना मज्जा संस्था हंसवति मुख्यशक्ति समन्विता हरिद्रा नैक रसिका सहस्रदल पद्मस्था सर्ववर्णोपशोभिता सर्वा युधरा शुक्लसंस्थिता सर्वतोमुखी सर्वौदनप्रीतचित्ता यागिन्यम्बा स्वरूपिणी स्वाहा स्वधा मतिर्मेधा श्रुतिस्मृतिरनुत्तमा पुण्यकीर्तिः पुण्यलब्धा पुण्यश्रवणकीर्तना पुलोमजार्चिता बन्धमोचनी बन्धुरालका विमर्शरूपिणी विद्या वियदादिजगत्प्रसूः सर्वव्याधिप्रसमनि सर्वमृत्युनिवारिणी अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी कात्यायिनी कालहन्त्री कमलाक्षनि ताम्बूलपूरितमुखी दाडिमी कुसुमप्रभा मृगाक्षी मोहिनी मुख्या मृडानि मित्ररूपिणी नित्यतृप्ता भक्तनिधिर्नियन्त्री निखिलेश्वरी मैत्र्यादिवासना लभ्य महाप्रलय साक्षिणि पराशक्ति परा निष्ठा प्रज्ञानघनरूपिणि माध्रीपानालसामत्ता मातृका मृणाल मृदु दोर्लता महनीया दया मूर्तिर्महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्री षोडशाक्षरी विद्या त्रिकूटा कामकोटिका कटाक्ष किंकरी भूत कमला शिरस्थिता चन्द्र पालस्थेन्द्र धनुप्रभा हृदयस्थार विप्रख्या त्रिकोणान्तर दाक्षायणी दैत्यहन्त्री दक्ष दरान्दोलित दीर्घाक्षी दरहासोज्ज्वलन्मुखी गुरुमूर्तिर्गुणनिधिर्गो गुहजन्मभूः गुहजन्मभूः देवेशीदण्डनीतिस्थ दहराकाशरूपिणी प्रतिपन्मुख्यराकान्तातिथिमण्डलपूजिता कलात्मिका कलानाधा काव्यालापविनोदिनी सचामलरमावाणी सव्यदक्षिणसेविता आदिशक्ति रमेयात्मा परमापावना कृतिः अनेककोटि कोटि ब्रह्माण्ड जननी दिव्यविग्रह क्लीङ्कारि केवला गुह्या कैवल्यपददायिनी त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्तिस्थिरसेश्वरी त्र्यक्षरी दिव्य गन्धाढ्या सिन्दूरतिलकाञ्चिता उमाशैलेन्द्र तनया गौरी गन्धर्व सेविता विश्वगर्भा स्वर्णगर्भा वरदा वागधीश्वरी ध्यानगम्या परिच्छेद्या ज्ञानदा ज्ञानविग्रह सर्ववेदान्तसंवेद्या सत्यानन्दस्वरूपिणी लोपामुद्रार्चिता लीला क्लुप्तब्रह्माण्डमण्डल अदृश्यदृश्यरहिता विज्ञा त्रिवेद्यवर्जिता योगिनी योगदा योग्या योगानन्दायुगन्धरा इच्छाशक्तिज्ञानशक्ति क्रियाशक्तिस्वरूपिणी सर्वाधारा सुप्रतिष्ठा सदसद्रूपधारिणी अष्टमूर्तिरजा जैत्री लोकयात्राविधायिनी एकाकिनी भूमरूपा निर्द्वैता द्वैतवर्जिता, अन्नदा वसुधा वृद्धा ब्रह्मात्मैक्यस्वरूपिणी बृहती ब्राह्मणी ब्राह्मी ब्रह्मानन्दा बलिप्रिया भाषारूपा बृहत्सेना भावा भाव भाव सुखाराध्या सुभकरी शोभना सुलभा गतिः राज राज्यदायिनी राज्यवल्लभा राजत्कृपा राजपीठनिवेशित निजाश्रिता राज्यलक्ष्मी कोशनाधा चतुरङ्गबलेश्वरी साम्राज्यदायिनी सत्यसन्धा सागरमेखला मेखला दीक्षिता दैत्यशमनी सर्वलोकवशङ्करी सर्वार्धदात्री सावित्री सच्चिदानन्दरूपिणी देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी सरस्वती सहस्रमयी गुहाम्बा गुह्यरूपिणी सर्वोपाधिविनिर्मुक्ता सदा शिवपतिव्रता सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी कुलोत्तीर्णा भगाराध्या माया मधुमतीमयी गणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया स्वतन्त्रा सर्वतन्त्रे श्री दक्षिणा मूर्तिरूपिणी सनकादिसमाराध्या शिवज्ञानप्रदायिनी चित्कलानन्दकलिका कलिका प्रेमरूपा प्रियङ्करी नामपारायणप्रीता नन्दि विद्यानटेश्वरी मिथ्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी लास्यप्रिया लयकरि लज्जारम्भादि वन्दिता भवदा वसुधा वृष्टि दवानला दौर्भाग्य तुल वा तूला विप्रभा भाग्याब्धिचन्द्रिका भक्त चित्त घना, घना। रोग पर्वत महेश्वरी महाकाली महाग्रासा महाशना अपर्णा चण्डिका चण्डमुण्डा सुरनिषूदिनी क्षराक्षरात्मिका विश्वधारिणी त्रिवर्गधात्री त्रिवर्गधा त्रिसुभगात्यम्बका त्रिगुणात्मिका स्वर्गापवर्गदा सुद्धा जपा पुष्पनिभाकृतिः ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता दुराराध्या दुरा पाटली कुसुमप्रिया महती मेरुनिलय मन्दारकुसुमप्रिया वीराराध्या विराड्रूपा विरजा वीरा विश्वतोमुखी प्रत्यग्रूपा पराकाश प्राणदा प्राणरूपिणी मार्ताण्डभैरवराध्या मन्त्रिणी न्यस्तराज्य धूः त्रिपुरे श्री जयत्सेना निस्त्रैगुण्या परा परा सत्यज्ञानानन्दरूपा सामरस्य परायणा कपर्दिनी कलामाला माला कामधुक् कामरूपिणि कला निरिक् काव्यकळ रसज्ञानसेव पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा क्षणा परं ज्योतिः परं धामा परमाणु परा परा पाशहस्ता पाशहन्त्री परमन्त्र मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती ब्रह्माणि ब्रह्मजननी बहुरूपा बुधा प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः प्राणेश्वरी प्राणदात्री पञ्चाशत्पीठरूपिणी विशृङ्खला विवित्तस्था वीरमाता वियत्प्रसोः मुकुन्द मुक्तिनिलया मूलविग्रहरूपिणी भावज्ञा भव रोगग्नि भव चक्रप्रवर्तिनि चन्दसारा शास्त्रसारा मन्त्रसारा तलोदरी उदारकीर्तिरुद्दाम वैभवा वर्णरूपिणि जन्म तप्त तप्तजन विश्रान्तिदायिनी सर्वोपनिषदुद्घुष्टा सान्त्यतीतकलात्मिका गम्भीरागघनान्तस्था गर्विता गानलोलुपा कल्पना रहिता काष्ठा कान्ता कान्तार्ध विग्रह कार्यकारण निर्मुक्ता कामकेली तरङ्गिता कनकनकटङ्का लीला विग्रह धारिणी अजाक्षय विनिर्मुक्ता मुग्धा क्षिप्रसादिनी अन्तर्मुख समाराध्या बहिर्मुख सुदुर्लभा त्रया त्रिवर्ग निरया त्रिस्था त्रिपुरमालिनी निरामया निरालम्बा स्वात्मा रामा सुधा श्रुतिः संसारपङ्ख यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी धर्माधारा धनाध्यक्षा धन धान्यविवर्धिनी विप्रिया विप्ररूपा विश्वभ्रमणकारिणी विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी अयो निर्योनि निलय कूटस्था कुलरूपिणी वीरगोष्ठीप्रिया वीर नैष्कर्म्यानादरूपिणि विज्ञानकलना कल्या विदग्धा भैन्दवासना तत्त्वाधिका तत्त्वमयी तत्त्वमर्धस्वरूपिणि सामगानप्रिया सौम्या सदा शिवकुटुम्बिनि सव्यापसव्यमार्गस्था सर्वा स्वस्था स्वभाव मधुरा धीरा धीर समर्चिता चैतन्याघ्य समाराध्या चैतन्यकुसुमप्रिया सदुदिता सदातुष्टा तरुणादित्यपाटला दक्षिणा दक्षिणाराध्या दरस्वेरमुखाम्बुजा कौलिनी केवलानभ्या कैवल्यपदनायिनी स्तोत्रप्रिया स्तुतिमती श्रुतिसंस्तुत वैभव मनस्विनी मानवति महेशी मङ्गलाकृतिः विश्वमाता जगद्धात्री विशालाक्षी विरागिणी प्रगल्भा परमोदारा परामोदा मनोमयी व्योमकेशि विमानस्था वज्रिणी वामकेश्वरी पञ्चयज्ञप्रिया पञ्चप्रेतमञ्चाधिसायिनी पञ्चमी पञ्चभूतेशी पञ्चसङ्ख्योपचारिणि शाश्वती शाश्वतैश्वर्या शर्मदाम्भुमोहिनी धरा धराधर सुता धन्या धर्मिणि धर्मवर्धिनि लोकातीता गुणातीता सर्वातीता स्यामात्मिका बन्धुककुसुमप्रख्या बाललीला विनोदिनी सुमङ्गली सुखकरी सुवेशाढ्या सुवासिनी सुवासिन्यर्चनप्रीता शोभना शुद्धमानसा बिन्दुतर्पण सन्तुष्टा पूर्वजा त्रिपुराम्बिका दशमुद्रा समाराध्या त्रिपुरा श्रीवशङ्करी ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी योनिमुद्रा त्रिखण्डेशी त्रिगुणाम्बा त्रिकोणगा अनघाद्भुतचारित्रा वाचितार्धप्रदायिनी अभ्यासादिशयज्ञाता षडध्वातीतरूपिणी अव्याज अव्याजकरुणामूर्तिरज्ञानध्वान्तदीपिका आबालगोपविदिता सर्वानुल्लङ्घ्यशासना श्रीचक्रराजनिलया श्रीमत्त्रिकुरसुन्दरी श्रीशिवाशिवशक्त्यैकरूपिणीलिताम्बिका एवं श्रीललितादेव्या नाम्नां साहस्रकं जगुः इति श्रीब्रह्माण्डपुराणे श्रीलितासहस्रनामस्तोत्रं सम्पूर्णम्